श्रीरुद्रं लघुन्यासम् ओमथात्मानघ्नं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसंकाशं त्रिनेत्रं पञ्चवक्त्रकं गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कां नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम् कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणम् वृषस्कन्धसमारूढम् उमादेहार्थधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तं सुरासुरनमस्कृतम् नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिं केवते आदित एव तीर्थे स्नात्वा उदेत्य शुचिः प्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत् प्रजनने ब्रह्म तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु भावोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठतु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यौ तिष्ठेतम् कर्णयोरश्विनौ तिष्ठेतम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्न्यादिरुद्रास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयोः शिवा शङ्करौ तिष्ठेतम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानं तिष्ठन्तु माग्मरक्षन्तु अग्निर्मे वाचि श्रितः वाग्हृदये हृदयं मयि अमृतं ब्रह्मणि सूर्यो न मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अमृतं ब्रह्मणि दिशो मे श्रिता श्रीताः श्रोत्रबं हृदये हृदयं मयि अमृतं ब्रह्मणि आपो मे तसि श्रितः ऋतो हृदये हृदयं मयि अमृतं ब्रह्मणि
पृथ्वी मे शरीरे श्रिता शरीरदं हृदयं मयि अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसुश्रिता लोमानि हृदयं मयि अमृतं ब्रह्मणि श्रितः बलतं हृदयं मयि अमृतं ब्रह्मणि पर्जन्यो मे मोहिनी श्रितः मूर्धा हृदयं मयि अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदयं मयि अमृतं ब्रह्मणि श्रितः आत्मा हृदयं मयि अमृतं ब्रह्मणि पुनर्मात्मनि श्रितः आत्मा हृदयं मयि अमृतं ब्रह्मणि पुनरमात्मा पुनरायुषिप्तः पुनरवणः वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपा अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषि अनुष्टुप् छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुष स एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वत्रत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कपचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वोषट् सर्वत्रत्वात्मने अस्त्राय फट् भूर्भुवुः सुवरोमिति दिग्बन्धः श्रीरुद्रं लघुन्यासम् ॐ अथात्मानघ्नं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसंकाशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कां नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम् कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणम् वृषस्कन्धसमारूढम् उमादेहार्थधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तं सुरासुरनमस्कृतम् नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्
बीजः सम्यक् ततो यजनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिं केवते आदित एव तीर्थे स्नात्वा उदेत्य शुचिः प्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत् प्रजनने ब्रह्म तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु भावोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठतु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यौ तिष्ठेतम् कर्णयोरश्विनौ तिष्ठेतम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्न्यादिरुद्रास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयोः शिवा शङ्करौ तिष्ठेतम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानं तिष्ठन्तु माग्मरक्षन्तु अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अमृतं ब्रह्मणि सूर्यो न मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अमृतं ब्रह्मणि दिशो मे श्रिता श्रीताः श्रोत्रबं हृदये हृदयं मयि अमृतं ब्रह्मणि आपो मे तसि श्रितः ऋतो हृदये हृदयं मयि अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरदं हृदये हृदयं मयि अमृतं ब्रह्मणि औषधिवनस्पतयो मे लोमसु श्रिता लोमानि हृदये हृदयं मयि अमृतं ब्रह्मणि श्रितः बलतं हृदये हृदयं मयि अमृतं ब्रह्मणि पर्जन्यो मे मोहिनी श्रितः मूर्धा हृदये हृदयं मयि अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अमृतं ब्रह्मणि श्रितः आत्मा हृदये हृदयं मयि अमृतं ब्रह्मणि पुनर्मात्मनि श्रितः आत्मा हृदयं मयि अमृतं ब्रह्मणि पुनरमात्मा पुनरायुषिप्तः पुनः रवणः वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपा
अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषि अनुष्टुप् छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुष स एष रुद्रो देवता। नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वत्रत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कपचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वोषट् सर्वत्रत्वात्मने अस्त्राय फट् भूर्भुवुः सुवरोमिति दिग्बन्धः। श्रीरुद्रं लघुन्यासम् ॐ अथात्मानघ्नं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसंकाशं त्रिनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कां नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम् कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणम् वृषस्कन्धसमारूढम् उमादेहार्थधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तं सुरासुरनमस्कृतम् नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिं केवते आदित एव तीर्थे स्नात्वा उदेत्य शुचिः प्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत् प्रजनने ब्रह्म तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु भावोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठतु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यौ तिष्ठेतम् कर्णयोरश्विनौ तिष्ठेतम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्न्यादिरुद्रास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु
पुरतः शूली तिष्ठतु पार्श्वयो शिवा शङ्करौ तिष्ठेतम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानं तिष्ठन्तु माग्मरक्षन्तु अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अमृतं ब्रह्मणि सूर्यो न मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अमृतं ब्रह्मणि दिशो मे श्रिता श्रीताः श्रोत्रबं हृदये हृदयं मयि अमृतं ब्रह्मणि आपो मे तसि श्रितः ऋतो हृदये हृदयं मयि अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरदं हृदये हृदयं मयि अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रिता लोमानि हृदये हृदयं मयि अमृतं ब्रह्मणि पन्यो श्रितः बलतं हृदये हृदयं मयि अमृतं ब्रह्मणि पर्जन्यो मे मोहिनी श्रितः मूर्धा हृदये हृदयं मयि अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अमृतं ब्रह्मणि श्रितः आत्मा हृदये हृदयं मयि अमृतं ब्रह्मणि पुनर्मात्मनि श्रितः आत्मा हृदयं मयि अमृतं ब्रह्मणि पुनरमात्मा पुनरायुषिप्तः पुनरवणः वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपा अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषि अनुष्टुप् छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वत्रत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वशत् निरूढपशुबन्धात्मने कपचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वोषट् सर्वकृत्वात्मने अस्त्राय फट् भूर्भुवुः सुवरोमिति दिग्बन्धः।